श्री गणेशाय नमः। अथ श्री लक्ष्मी कवचं विनियोगः। ओम अस्य श्री लक्ष्मी कवच स्तोत्रस्य श्री ईश्वरो देवता अनुष्टुप् छन्दः श्री लक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ओम लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठितः। नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यंगे सदावतु समेश्वरी। विशालाक्षी योगमाया कौमारी चक्रणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयंकरी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी। जयंकरी महारौद्री सिद्धिदात्री शुभंकरी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं। भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तितम्। भोर्जपत्रे समालिख्या रोचना कुङ्कुमेन तु। धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रा धनार्थी लभते धनम्। मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः। गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत्। धारेद्यविकण्ठे च अथवा वामबाहुके। यः पठेत् नियतं भक्त्या स एव विष्णुभवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वापि शृणुयात् श्रावयेद्यति। सर्वपापविमुक्तस्तु लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा च रणमध्यतः। पठनात् धारणाद्यस्य जयमाप्नोति निश्चिताम्। अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति। सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनम्। शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासो विप्रवक्रतः। सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते। मृत्वत्सा जीववत्सा त्रिमासां श्रवणं यदि। रोगी रोगात् विमुच्येत पठनात् मासमध्यतः। लिखित्वा भोर्जपत्रे च अथवा ताडपत्रके। स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेत् ध्रुवम्। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठितः।
नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रमापत्नी तु प्रत्यंगे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तितां भोर्जपत्रे समालिख्या रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनं मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारेद्यविकण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्यस्य जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा 3 मासां श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भोर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठितः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रमापत्नी तु प्रत्यंगे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी
जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तितं भोर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनं मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारयेद्यविकण्ठे च अथवा वामबाहुके यः पठेत् नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनात् धारणाद्यस्य जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या 2 मासो विप्रवक्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा 3 मासां श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भोर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठितः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रमापत्नी तु प्रत्यङ्गे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव
त्रिषु लोकेषु कीर्तिताम् भोर्जपत्रे समालिख्या रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनम् मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारयेद्य विकण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिम् संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्यस्य जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनां शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासो विप्रवक्त्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा त्रिमासां श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भोर्जपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठितः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रमा पत्नी तु प्रत्यङ्गे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनम् भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तिताम् भोर्जपत्रे समालिख्या रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनम् मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारयेद्य विकण्ठे च अथवा वामबाहुके
यः पठेन्नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्यस्य जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनां शृणुयाद्यः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा 3 मासां श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भोज्यपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठितः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रमापत्नी तु प्रत्यंगे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव 3 लोकेषु कीर्तिताम् भोज्यपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनं मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारयेद्यविकण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वा पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्यस्य
जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनां शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासो विप्रवक्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा त्रिमासां श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भोज्यपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम् ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठितः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रमापत्नी तु प्रत्यङ्गे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तिताम् भोज्यपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनं मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारयेद्यविकण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनात् धारणाद्यस्य जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनां शृणुयाद्यः शुद्धबुद्ध्या द्वौ मासो विप्रवक्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा त्रिमासां श्रवणं यदि रोगी रोगात् विमुच्येत
पठनात्मासमध्यतः लिखित्वा भोज्यपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी धारके पाठके चैव निश्चला निवसेत् ध्रुवम्। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठितः नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी रमा पत्नी तु प्रत्यङ्गे सदावतु समेश्वरी विशालाक्षी योगमाया कौमारी चक्रणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूटनिवासिनी भयं हरतु भक्तानां भवबन्धं विमच्यतु कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात् एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तिताम् भोज्यपत्रे समालिख्या रोचना कुङ्कुमेन तु धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति अपुत्रो लभते पुत्रा धनार्थी लभते धनं मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत् धारयेद्यविकण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुभवद्भवेत् मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले पठेद्वापि शृणुयात् श्रावयेद्यति सर्वपापविमुक्तस्तु लभते परमां गतिं संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा च रणमध्यतः पठनाद्धारणाद्यस्य जयमाप्नोति निश्चिताम् अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनं शृणुयाद्यः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते मृत्वत्सा जीववत्सा 3 मासां श्रवणं यदि रोगी रोगात् विमुच्येत पठनात् मासमध्यतः लिखित्वा भोज्यपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित् शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी
धारके पाठके चैव निश्चला न्यवसेत् ध्रुवम्। ॐ लक्ष्मी मे जाग्रतः पातु कमला पातु पृष्ठितः। नारायणी शीर्षदेशे सर्वाङ्गे श्रीस्वरूपिणी। रमापत्नी तु प्रत्यङ्गे सदावतु समेश्वरी। विशालाक्षी योगमाया कौमारी चक्रणी तथा। जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयङ्करी महोदरी। कृष्णपरायणा देवी श्रीकृष्णमनमोहिनी। जयङ्करी महारौद्री सिद्धिदात्री शुभङ्करी। सुखदा मोक्षदा देवी चित्रकूटनिवासिनी। भयं हरतु भक्तानां भवबन्धं विमोचतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः। त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनम्। भीतिर्विनाशनश्चैव त्रिषु लोकेषु कीर्तितम्। भोजपत्रे समालिख्य रोचना कुङ्कुमेन तु। धारणात् गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्रा धनार्थी लभते धनम्। मोक्षार्थी मोक्षमवाप्नोति कवचस्य प्रसादतः। गर्भणी लभते पुत्रं वन्ध्या च गर्भणी भवेत्। धारयेद्यविकण्ठे च अथवा वामबाहुके। यः पठेत् नियतं भक्त्या स एव विष्णुभवद्भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वापि शृणुयात् श्रावयेद्यति। सर्वपापविमुक्तस्तु लभते परमां गतिम्। सङ्कटे विपदे घोरे तथा च गहने वने। राजद्वारे च नौकायां तथा च रणमध्यतः। पठनाद्धारणाद्यस्य जयमाप्नोति निश्चिताम्। अपुत्रा च तथा वन्ध्या त्रिपक्षां शृणुयाद्यति। सुपुत्रां लभते सा तु दीर्घायुष्कां यशस्विनम्। शृणुयाद्यः शुद्धबुद्ध्या 2 मासो विप्रवक्त्रतः। सर्वकामानमवाप्नोति सर्वबन्धात् विमुच्यते। मृत्वत्सा जीववत्सा 3 मासां श्रवणं यदि। रोगी रोगात् विमुच्येत पठनात् मासमध्यतः। लिखित्वा भोजपत्रे च अथवा ताडपत्रके स्थापयेन्नियतं गेहे नाग्निचौरभयं क्वचित्। शृणुयात् धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्नाः सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला न्यवसेत् ध्रुवम्।